आचार्य श्री मानतुंग गुरुवे नमः। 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 आपके पास जो पेपर है, पेपर में मंत्र जाप है। बहुत श्रद्धा के साथ मंत्र जाप की 27 टाइम आराधना करेंगे। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जवरोपशमनम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं भगवते भय भीषण हराय नमः। ओम नमो भगवते क्षुद्रोपद्रव शांतिकारिणी रोग कष्ट जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। ओम नमो भगवते क्षुद्रोपद्रव शांतिकारिणी रोग कष्ट जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। ओम नमो भगवते क्षुद्रोपद्रव रोग कष्ट जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। ओम नमो भगवते क्षुद्रोपद्रव शांतिकारिणी रोग कष्ट जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। ओम नमो भगवते क्षुद्रोपद्रव शांतिकारिणी रोग कष्ट जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। ओम नमो क्षुद्रोपद्रव शांतिकारिणी रोग कष्ट जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। ओम नमो भगवते क्षुद्रोपद्रव शांतिकारिणी जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। ओम नमो भगवते क्षुद्रोपद्रव शांतिकारिणी रोग कष्ट जवरोपशमनम शांतिं कुरु कुरु स्वाहा। ओम ह्रीं भगवते भयभीषण हराय नमः। रिद्धि मंत्र जाप करेंगे। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। ओम ह्रीं अर्हम नमो अखिल महासाण ज्रौं ज्रौं नमः स्वाहा। बीज अक्षर का जाप करेंगे। सभी को बोलना है पंग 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 पंग। सचां दशामुपगताच्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्ध मृत्या भवन्ति मकरध्वजतुल्यरूपाः उद्भूतभीषणजलोदरभारभुग्नाः स्वचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपाः उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपा उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपा उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपाः उद्भूतभीषणजलोदरभार शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति ध्वजतुल्यरूपा उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपा उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपा उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपा उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपाः उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्ध मृत्या भवन्ति मकरध्वजतुल्यरूपाः उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपाः उद्भूतभीषणजलोदरभारभुग्नाः शोचां दशामुपगता श्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपाः उद्भूतभीषणजलोदरभार। भोगना सोचां दशामुपगताश्च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकर ध्वजतुल्यरूपा उद्भूत भीषण जलोदर भोगना सोचां दशामुपगता च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकर ध्वजतुल्यरूपा उद्भूत भीषण जलोदर भोगना सोचां दशामुपगता च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकर ध्वजतुल्यरूपा उद्भूत भीषण जलोदर भोगना सोचां दशामुपगता च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकर ध्वजतुल्यरूपा उद्भूत भीषण जलोदर भोगना सोचां दशामुपगता च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकर ध्वजतुल्यरूपा उद्भूत भीषण जलोदर भोगना सोचां दशामुपगता च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मृत्या भवन्ति मकर ध्वजतुल्यरूपा मृत्या भवन्ति मकर ध्वजतुल्यरूपा। आदिनाथ भगवान के चरणों में अपने भावों से अर्घ्य अर्पित करेंगे। ओम ह्रीं दाहा ताप जलोदर दशा कुष्ठ सन्निपात आदि रोग हराए क्लीं महाबीज अक्षर सहिताय हृदय स्थिताय श्री वृषभनाथ जिनेन्द्राय नमः। अर्घ्यम निर्वपामिति स्वाहा। ओम ह्रीं दाहा चाप ताप जलोदर अष्ट दशा कुष्ठ सन्निपात आदि रोग हराए क्लीं महाबीज अक्षर सहिताय हृदय स्थिताय श्री वृषभनाथ जिनेन्द्राय नमः। अर्घ्यम निर्वपामिति स्वाहा। ओम ह्रीं दाह ताप जलोदर अष्टादश कुष्ठ सन्निपात आदि रोग हराए क्लीं महाबीज अक्षर सहिताय हृदय स्थिताय श्री वृषभनाथ जिनेन्द्राय नमः। अर्घ्यम निर्वपामिति स्वाहा। अपने अपने स्थान पर खड़े हो जाएंगे। हाथों को आकाश की ओर ऐसे कटोरी के जैसा बनाकर हाथों को आकाश की ओर अनुभव करेंगे। इस संपूर्ण ब्रह्मांड में, इन दसों दिशाओं में आदिनाथ भगवान के जितने भी शुभ तरंगे, शुक्ल ऊर्जा विद्यमान है, जितने भी पुण्य ऊर्जा विद्यमान है, वो इन दिशाओं से निकलकर, ब्रह्मांड से निकलकर हमारे सिर के ऊपर एक पिंड बन गई है। ऊर्जा का, तरंगों का एक पिंड अपने सिर के ऊपर, अपने सिर के ऊपर कुछ महसूस करें। आदिनाथ भगवान के शासनकाल में जितने भी गणधर भगवान हुए, केवल ज्ञानी भगवान हुए, मति ज्ञानी, श्रुत ज्ञानी, अवधि ज्ञानी, मन पर्यव ज्ञानी, साधु साध्वी, श्रावक श्राविका, बुद्ध पुरुष, महापुरुष, जितने भी दिव्य शक्तियां हुई, उन सब की शुभ तरंगे पूरी शुक्ल पॉजिटिव वाइब्रेशन। आपके सिर के ऊपर ऊर्जा का जो एक पिंड बना है उसमें समाहित हो गए हैं। अब आपने अपनी भावना से पूरा इमेजिन करना है कि आपके सिर पर जो ऊर्जा का पिंड बना है वो एक कलश बन गया है, पीले रंग का कलश बन गया है। उस कलश को आपने अपने हाथ में पकड़ लिया है। हाथ की पोजीशन वैसे बनाओ जैसे कलश को पकड़ा हुआ है। बहुत गहराई से पावर के साथ इमेजिनेशन पावर आपकी सुपर होनी चाहिए। कलश को हाथों में पकड़ा है, पीले रंग का कलश है। कलश के ऊपर श्रीफल रखा हुआ है। कलश के चारों ओर श्री आदिनाथाय नमः, श्री आदिनाथाय नमः अंकित है। ये मंगल कलश आप सभी ने हमारे समक्ष जो जल से भरा हुआ घट रखा हुआ है, जल से भरा जो कलश रखा है, अपने भावना बल से उसमें प्रवेश कराना है। अनुभव कीजिए कि आपके हाथ में जो कलश है वो आपने जल में प्रवेश करा दिया है जल में। एक एक कलश सबने जल में उतार दिया है। परमात्मा की दिव्य तरंगों से ये जल दिव्य औषधि बन गया है, एकदम शक्तिशाली बन चुका है। प्रार्थना करेंगे, हे आदिनाथ भगवान, आपकी शुभ तरंगों से, आपकी अनंत पुण्य ऊर्जा से, आपके अनंत शक्ति बल से ये जल दिव्य औषधि बन गया है, दिव्य औषधि बन गया है, दिव्य औषधि बन गया है। हे आदिनाथ भगवान, आपकी अनंत शुभ तरंगों से ये जल दिव्य अमृत बन गया है, दिव्य अमृत बन गया है, दिव्य अमृत बन गया है। जो भी इस जल को ग्रहण करेगा वो आदि व्याधि रोगों से हमेशा के लिए मुक्त हो जाएगा, हमेशा के लिए मुक्त हो जाएगा, हमेशा के लिए मुक्त हो जाएगा। जहाँ जहाँ इस जल का प्रयोग होगा वहाँ सुख, शांति, समृद्धि और मंगल का वास होगा, और मंगल का वास होगा, और मंगल का वास होगा। 3 बार अपने संकल्प को याद कीजिए और अनुभव कीजिए कि परमात्मा की दिव्य तरंगों से आपका संकल्प पूरा हो चुका है, हो चुका है, हो चुका है। ऐसा आपने अनुभव करना है। बोले श्री आदिनाथ भगवान की। बोले।